अस्मान् विश्वदत्तमयक्ष्मया वरिभुजा नमस्ते अस्त्वायुधाय नाददाय विष्णवे उपाभ्यां तदे नमो बाहुभ्यां तवदन्वने परिते धन्वनो हेतिरस्मान्नुक्तविस्वदः अधो हृदिस्तवारे अस्मन्निधे हितं नमस्तेऽस्तु भगवन् विश्वेश्वरातये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्येनां पतये नमो नमः कृष्णवीताय धावते सत्त्वानां पतये नमः नमः सहमानाय निव्याधना व्याधिनीनां पतये नमो नमः गगुभाय निषङ्गिणे स्थेनानां पतये नमो नमो निषङ्गिण इषितिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जुगागं सद्योमुष्णतां पतये नमो नमो सिमध्यो नक्तं चरद्यः प्रकृन्तानां पतये नमो नमो उष्णीषिणे गिरिचराय क्लुञ्चानां पतये नमो नमः इषुमध्यो धन्वाभिभ्यश्च वो नमो नमो दक्षभ्यो रथकारेभ्यश्च वो नमो नमो कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमो इषुकृभ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगेभ्यश्वनिभ्यश्च वो नमो नमो श्वभ्यो शपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कबर्धिने च गुप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवविष्टाय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वृक्षाय च नमो वर्चाय च वर्चाय च नमो मेघ्याय च विद्युज्जाय च नम येध्रियाय च तप्याय च नमो वाच्याय च रश्म्याय च नमो वास्तव्याय च वास्तुवाय च हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमस्तीर्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाद्याय च नमः शुष्प्याय च भेण्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः किगंसराय च दक्षिणाय च नमः कबर्धने च पुलस्ते च नमः गोट्याय च गृक्याय च नमः तल्भ्याय च घेक्याय च नमः काट्याय च गक्वरेष्टाय च नमो हृदयाय च निवेश्याय च नमः पाकं सव्याय च रजस्याय च नमः शुष्क्याय च हरिच्याय च नमो लोप्याय